अतः नपुंसकलिङ्गे सूत्राणि वेगम् अत्यन्तवेगेन पठितानि। आं महोदय। कथञ्चित् पुनः आं महोदय। नपुंसकलिङ्गस्य एव पारायणं कुरु। आं महोदय, करोमि। अतो अतोऽङ्गात् क्लीबात् स्वमोरम् अमिपूर्वः ज्ञानम् एङ्घ्रस्वादिति हल्लोपः हे ज्ञान नपुंसकाच्च क्लीबाद् औङ्गः शीस्यात् भसंज्ञायां यस्येति च इकारे तद्धिते च परे भस्येवर्ण अवर्णयोः लोपः। भस्य इवर्ण अवर्णयोः लोपः। आं महोदय। ईकारे तद्धिते च परे। आं महोदय। ईकारे तद्धिते च परे भस्य इवर्ण अवर्णयोः लोपः इत्यल्लोपे प्राप्ते औङ्गः श्यां प्रतिषेधो वाक्यः ज्ञाने दशसोः शिः ईबाद् अनयोः शिः स्यात्। सर्वनाम स्थानं शीत्येतद् उक्तसंज्ञं स्यात्। नपुंसकस्य झलसः झलन्तात् झलन्तस्य अजन्तस्य च क्लीबस्य नुम् स्यात् सर्वनाम स्थाने। मिदचोऽन्त्यात् परः अचामध्यः अचामध्यो यः अन्त्यस्य क्षम्यताम्, पुनः पठामि। अचामध्यः यः अन्त्यः तस्मात् परः अचामध्यः इत्यस्ति वा? अचामध्ये। आं महोदय, क्षम्यताम्। अचामध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्त्यावयवः विद् स्यात्। उपधादीर्घः ज्ञानानि पुनस्तद्वद् शेषं पुंवत् एवं धनवनफलादयः अदड्डतरादिभ्यः पञ्चभ्यः येभ्यः क्लीवेभ्यः स्वमोर् अदड्डादेशः स्यात्। टेः इति भस्य टेर्लोपः। कतरत् कतरद् कतरे कतराणि हे कतरत् शेषं पुंवत् एवं कतरम् इतरत् अन्यत् अन्यतरत् अन्यतमस्य अन्यतममित्येव। एकतरत् एकतरात् प्रतिषेधो वाच्यः एकतरम्। क्षम्यताम्। एकतरात् प्रतिषेधो वक्तव्यः एकतरम्। ह्रस्वो नपुंसके प्रातिपदिके अजन्तस्येत्येव दीपं ज्ञानवत्। आं महोदय। अजन्तस्येत्येव ह्रस्वो नपुंसके प्रातिपदिकस्य अजन्तस्येत्येव श्रीपं ज्ञानवत्। द्वौ द्वौ त्रीणि त्रीणि। स्वपूर्नपुंसकात् लुक् स्याद् वारि इकोचि विभक्तौ इगन्तस्य क्लीबस्य नुमचि विभक्तौ वारिणी वारीणि न लुमतेति अस्य अनित्यत्व पक्षे संबुद्धिनिमित्तो गुणः। हे वारे हे वारी आंगो ना वारिणी क्षम्यतां वारिणा घेर्ङिति गुणे प्राप्ते रुध्यौ तत् रुध्यौ
भाव गुणेभ्यो नुम् पूर्वप्रतिषेधेन वारिणे वारिणः वारिणोः नुमचिरेति नुट् वारिणां वारिणि हलादौ हरिवत् अस्ति दधि सक्थि अक्ष्णाम् अनङ्गुदात्तः येषाम् अनङ् स्यात् टादावचि अल्लोपोनः अङ्गावयवः असर्वनामस्थान यजादिस्वादिपरः यः अन् तस्य अकारस्य लोपः दध्ना दध्ने दध्नः दध्नः दध्नोः दध्नोः विभाषा इष्योः अङ्गावयवः असर्वनामस्थान यजादिस्वादिपरः यः अन् तस्य अकारस्य लोपः वा स्यात् यस्योः परयोः दध्नि दधनि पेशं वारिवत् एवम् अस्थि सक्थि अक्ष्णि अक्षि क्षम्यताम् अस्थि सक्थि अक्षि सुधि सुधिनी सुधीनि हे सुधे हे सुधि तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य प्रवृत्तिनिमित्तैक्ये भाषितपुंस्कम् इगन्तं क्लीबं पुंवद् क्षम्यताम् पुंवद्वा तादावचि सुधिया सुधिया सुधिने क्षम्यताम् सुधिना इत्यादि मधु मधुनी मधुनी हे मधो हे मधु सुलु सुलुनी सुलूनी सुलुनेत्यादि धातृ धातृणी धातॄणि हे धातः हे धातृ धातॄणाम् एवं ज्ञात्रादयः ये च इघ्रस्वादेशे आदिश्यमानेषु ह्रस्वेषु ये च इगो वा स्यात् इगेव स्यात् क्षम्यताम् इग् एव स्यात् क्षम्यतां महोदय ये च इक् एव स्यात् प्रद्युनि प्रद्युनेत्यादि परीणि क्षम्यताम् प्ररीणि क्षम्यताम् प्ररीणा एकदेशविकृतमनन्यवत् प्लराभ्यां प्लरीणां सुलु सुलु क्षम्यतां सुनु सुनुनि सुनूनि सुनुनेत्यादि इति अजन्त नपुंसकलिङ्गाः इदानीं गतकक्षायाम् अस्माभिः अन्ते शब्दाः महता वेगेन दृष्टाः तेषां प्रक्रिया ज्ञाता वा अहं तु ज्ञातवान् एव महोदय तर्हि समस्या नास्ति खलु अग्रे गन्तुं शक्नुमः खलु आं महोदय तर्हि अनन्तरं हलन्तशब्द प्रकरणं पश्यामः हलन्तशब्दाधिकारः इत्युच्यते तत्र इदानीं नाम प्रथमम् अजन्त प्रकरणमित्यारभ्य आ इ उ ऋ नाम क्रमशः माहेश्वरसूत्रे यः वर्णक्रमः अस्ति तं क्रमम् आधारीकृत्य अत्र
प्रातिपदिकानि गृहीतानि एवं खलु एतावत्पर्यन्तं त्रिषु लिङ्गेषु औ इत्येतावत्पर्यन्तं सर्वाणि प्रातिपदिकानि दृष्टानि तदनन्तरं व्यञ्जनान्तानि प्रातिपदिकानि अत्र आरभ्यन्ते तत्र व्यञ्जनं नाम मातृकापाठे कख गघ इति क्रमः वर्तते परन्तु सः क्रमः अत्र न स्वीक्रियते माहेश्वरसूत्रेषु यः क्रमः अस्ति सः क्रमः अत्र स्वीक्रियते अवगतं वा अतः अत्र व्यञ्जन शब्दाधिकारे प्रथमं हकारान्ताः आरभ्यन्ते इदानीं तत्र हकारान्त नाम हायवरलयमगणन इति एवं क्रमेण प्रक्रिया गच्छति अवगतं वा आं महोदय परन्तु सर्वत्र सर्वव्यञ्जनान्तानि प्रातिपदिकानि न सन्ति हकारान्तानि सन्ति यकारान्तं प्रातिपदिकं किमपि नास्ति आं महोदय एवं यत्र यत्र प्रातिपदिकं सम्भवति तत्तद् व्यञ्जनान्तं तत्तदेव अत्र उच्यते यत्र प्रातिपदिकमेव नाम तादृश विशिष्टं प्रातिपदिकमेव न सम्भवति तत्र तन्नोच्यते अवगतं वा तत्र सर्वप्रथमं हकारान्तः आरभ्यते हकारान्तेषु लिह् इति प्रातिपदिकं लिह् इति एतत्तु कृदन्तं प्रातिपदिकम् अवगतं वा लेढि इत्यर्थे लिह् इत्यस्मात् धातोः क्विप्रत्यये सति तस्य लोपो भवति क्विप्रत्ययः सर्वलोपी इत्युच्यते एवञ्च अत्र लिह् इत्येव भवति एतत्तु इदानीं आं महोदय कृदन्तं प्रातिपदिकं सम्पन्नं प्रातिपदिकम् इति कृत्वा अस्मात् प्रातिपदिकात् प्रथमेकवचनविवक्षायां सुप्रत्ययः क्रियते लिह् सु इति वर्तते इदानीं प्रक्रिया इदानीं किं भवति अत्र लिह् सु इत्यस्ति खलु महोदय तत्र उपदेशे जननासिके इति सूत्रेण उकारस्य संज्ञायां तस्य लोपः इति सूत्रेण तस्य लोपः भवति इदानीं तस्य कथनस्य तत्तु इदानीं तत्तु डिफाल्ट् तस्य सर्वदा कथनस्य अपेक्षा नास्ति आरम्भे एतद् भवतां बुद्धौ सम्यक् प्रविष्टं स्यात् इति कृत्वा मया वाचितम् अवगतं वा आं महोदय आं महोदय इतः परं अत्र विशिष्टानि कार्याणि उच्यन्ते केवलं विशिष्टकार्याणि पश्यामस्तर्हि पर्याप्तं तानि तु भवन्ति तानि नोच्यन्ते इति कृत्वा तानि न सन्ति अत्र न प्रवर्तन्ते इति नास्ति तानि प्रवर्तन्ते परन्तु अत्यन्तं सामान्याः विषयाः ते इति कृत्वा तेषां कथनेन पुनः पुनः समयस्य वैयर्थ्यं भवति तावदेव तेन किमपि साध्यमानं न भवति परन्तु परीक्षायां तावत् सर्वं लेखनीयम् अहमेवम् उक्तवान् इति कृत्वा परीक्षायां न लेखनीयम् इति नास्ति आं महोदय आम् एवञ्च इदानीं लिह् इत्यस्ति हलन्त्यम् इति सूत्रेण सकारस्य लोपः कस्य हलन्त्यं सकारस्य लोपः वा रामासु इत्यत्र किं जातं सकारस्य लोपः कृतः वा तत्र महोदय अत्र लिह् इति एकः तद् नास्ति तत्र द्वौ व्यञ्जनौ स्तः खलु महोदय अतः अन्त्यव्यञ्जनस्य लोपः भवति खलु केन सूत्रेण लोपः भवति केन सूत्रेण इदानीं न स्मरामि तदेव समस्या अस्ति हल्ङ्याभ्यो दीर्घात् हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् महोदय हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् सूत्रेण सुलोपः प्राप्नोति तर्हि अन्यत् किं भवति यदा प्राप्नोति इति उच्यते तदा तद् बाधित्वा अन्यत् किमपि भवेत् इति वक्तव्यं वा न वा आं महोदय अन्यत्रापि सुलोपः अस्ति खलु महोदय कुत्र अन्यत्र न अत्रैव लिह् सु इत्यवस्थायां किं प्राप्नोति किं प्रवर्तते आं महोदय एतदेव अस्ति वा तर्हि हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण सुलोपः लिह् इति रूपं सिद्ध्यति सिद्धं न सर्वप्रथमम् अयं कश्चन दोषः तया लिह् शब्दः ज्ञायते वा न वा
न ज्ञायते महोदय। तर्हि तद् प्रक्रियायाः दर्शनस्य अपेक्षा एव नास्ति। प्रथमं शब्दम् उद्घाट्य पठ। लिह् महोदय। लिट् लिहो लिट् लिहौ लिहः लिट् लिड् इति लिहं रूपद्वयमस्ति वा लिहौ नास्ति वा? लिहः। न न न, तत्र लिट् आं लिड् इति महोदय, लिट् रूपद्वयमस्ति। इति अस्ति, लिट् इति अस्ति। लिट् लिड् रूपद्वयं भवति। आं महोदय, सन्ति। आम् रूपद्वयम् अस्ति, द्वे रूपे स्तः। आं महोदय। आं महोदय। हकारान्तः पुंलिङ्गः लिह् शब्दः। लिट् लिहौ लिहः हे लिट् हे लिहौ हे लिहः लिहं लिहौ लिहः लिहा लिड्भ्यां लिड्भिः लिहे लिड्भ्यां लिड्भ्यः लिहः लिड्भ्यां लिड्भ्यः लिहः लिहोः लिहां लिहि लिहोः लिट्सु लिट्सु। लिट्सु लिट्सु। आं महोदय, लिट्सु। आम्। पुनः पठ, एकवारं पठनेन नैव आयाति। आं महोदय। हकारान्तः पुंलिङ्गः लिह् शब्दः। लिट् लिहौ लिहः हे लिट् हे लिहौ हे लिहः लिहं लिहौ लिहः लिहा लिड्भ्यां लिड्भिः लिहे लिड्भ्यां लिड्भ्यः लिहः लिड्भ्यां लिड्भ्यः लिहः लिहोः लिहां लिहि लिहोः लिट्सु लिट्सु। आं महोदय। आगतः वा अयं शब्दः इदानीम्? आं महोदय, आगतः। इदानीम् अदृष्ट्वा प्रयत्नं कुरु। आं महोदय, प्रयत्नं करोमि। हकारान्तः पुंलिङ्गः लिह् शब्दः। लिट् लिहौ लिहः हे लिट् हे लिहौ हे लिहः लिट् लिहौ लिहः पुनः पुनः पठामि। लिट् लिहौ लिहः हे लिट् हे लिहौ हे लिहः लिहं लिहौ लिहः लिहा लिड्भ्यां लिड्भिः लिहे लिड्भ्यां लिड्भ्यः लिहः लिड्भ्यां लिड्भ्यः लिहः लिहोः लिहां लिहि लिहोः लिट्सु लिट्सु। महोदय। इदानीम् आगतं वा? आं महोदय, आगतम्। तर्हि इदानीम् अत्र सुलोपानन्तरं का अवस्था अस्ति? लिह् इति अवस्था अस्ति। अस्याम् अवस्थायाम् अत्र सूत्रम् आरभ्यते। सूत्रं पश्य। आं महोदय, होढः इति सूत्रमस्ति। अनुक्ति। एकक्षणं महोदय। होढः इति सूत्रं झलो झलि इति सूत्रात् झलि इति अनुवर्तते। कोः संयोगाद्योरन्ते च इति सूत्रात् अन्ते इति अनुवर्तते। पदस्य इति अधिक्रियते। पूर्वत्र सिद्धम् इत्यपि अधिक्रियते। अतः ठः ढः झलि अन्ते पदस्य इति लब्धम्। नाम हः ढः झलि अथवा पदस्य अन्ते। झलि नाम झल् प्रत्याहारवर्णे परे अथवा पदस्य अन्ते यः हः तस्य हः हकारस्य स्थाने ढः ढकारादेशो भवति। अवगतं वा? हः ढः हः इति षष्ट्यन्तम्।
मोदिस्वारः इत्यादिषु महा कथं इति ज्ञातव्यं महोदय? कथं ज्ञातव्यम् अत्र इत्युक्ते इदानीं कः इदानीं झेलि इत्यपि षष्ट्यन्त्यवद् इत्येव दृश्यते खलु महोदय, ढः इति, परन्तु तत् आदेशः इति उच्यते। उत्तरसूत्रं पश्य, तदनन्तरसूत्रं पश्य। न महोदय, तदनन्तरसूत्रं दादीर्धातोः तदेव वा? इदानीं दादेः धातोः, इदानीं दादेः धातोः इति तत्र अस्ति। वस्तुतः एतत् सर्वं नाम किञ्चित् एम्बिगुयेशन् इव भवति। अस्माभिः चिन्तनं कृत्वा अत्र एतत् विभक्त्यन्तमेव इति निश्चेतव्यं। तत् चिन्तनाय किञ्चित् पूर्वापरज्ञानम् अपेक्षितम्। इदानीं दादेः धातोः घः इत्युक्तम्। इदानीं दादेः धातोः नाम दकारादिः यः धातुः, इदानीं अत्रापि नाम हः इति अनुवर्तते। पश्य, अत्र हः इति अनुवर्तते वा न? महोदय अनुवर्तते, अनुवर्तते महोदय। झलि हः अन्ते इति एते त्रीणि अपि अत्रापि अनुवर्तते। तानि सर्वाणि प्रायः अस्मिन् प्रकरणे सर्वत्रापि गच्छन्ति। हः इति तु किञ्चित् अत्रैव नाम द्वित्रेषु सूत्रेषु गच्छति। तिष्ठति, तत्तु भवतु नाम। इदानीं दादेः धातोः इति वर्तते, हः इति अनुवृत्तम्। इदानीं हः नाम हः इति दादेः इति एतद् उभयं धातोः विशेषम्। अन्यस्य सम्भवः नास्ति। यतः हः दादेः धातोः इति खः इत्यस्ति। अवगतं वा? एतत् सर्वं ट्रैल् एण्ड् एरर् मेथड् आधारीकृत्य अस्माभिः निश्चेतव्यं भवति वस्तुतः। इदानीं दादेः धातोः हान्तस्य नाम हः इति धातोः इति विशेषणमिति कृत्वा येन विधिस्तदन्तस्य इति परिभाषया धातोः इति हान्तस्य धातोः इति लब्धम्। इदानीं दादिः धातुः हान्तः धातुः इत्युक्ते धातुपाठे धातवः तादृशाः धातवः सन्ति। अवगतं वा? महोदय, आं महोदय। दकारादिः हान्तः। अतः उत्तरसूत्रेषु अनुवृत्त्यादिकं दृष्ट्वा अथवा तस्मिन्नेव सूत्रे इदानीं हः ठः इति हः इति प्रथमान्तं ढः इत्यपि षष्ट्यन्तम् इति वक्तुं शक्यते। नाम ढकारस्य स्थाने हकारादेशो भवति झलिपरे अथवा पदान्ते इत्यर्थः यदि स्वीक्रियेत तर्हि कुत्रापि तादृशलक्ष्यं नाम न दृश्यते। आं महोदय, ढकारान्तः नास्ति इति कृत्वा नाम ढकारस्य स्थाने हकारादेशानन्तरं यदागच्छति तत् शिष्टलक्ष्यं स्यात् खलु। इदानीम् एतेषां सर्वेषां सूत्राणाम् अर्थः किमर्थम् उच्यते इत्युक्ते शिष्टलोकप्रयोगाणां संस्काराय नाम शिष्टैः इमे प्रयोगाः कृताः सन्ति, एतेषां संस्कारः एवं रूपेण भवति इति वक्तुम् उच्यते। इदानीं ढकारस्य स्थाने हकारादेशो भवति इति उच्यते, तर्हि तादृशशिष्टलक्ष्यं किमपि नास्ति। आं महोदय। अतः शिष्टलक्ष्यानुसारेण अत्र हः इति षष्ट्यन्तं ढः इति प्रथमान्तम् इति अङ्गीकर्तव्यं जातम्। नाम ट्रैल् एण्ड् एरर् मेथड् आधारीकृत्य ट्रैल् एण्ड् एरर् मध्ये एवमेव क्रियते खलु। प्रथमम् एतत् समाधानम् इति किञ्चित् चिन्तनीयम्। एवं चिन्तिते अतः अस्माभिः समाधानं ज्ञायते। शिष्टलोक प्रयुक्ताः शब्दाः साध्याः संस्कार्याः, अतः समाधानम् अस्माभिः ज्ञायते। तत् समाधानं कथं सिद्ध्यति इत्येतदर्थम् अत्र उपपादनं कर्तव्यम्। आं महोदय, अवगतं महोदय। एवञ्च प्रकृते अर्थः कः सम्पन्नः? एकक्षणं। झलिपरे पदस्य हकारान्तस्य पदस्य ढः भवति। एवं ढः भवति। एवम् इदानीम् अत्र तथा अस्ति वा नास्ति वा? आं महोदय, हकारस्य पदान्ते झलिपरे वा ढकारादेशः वा इति कथमागतं महोदय?
इति कुत्र अस्ति वा इति अस्ति वा तत्र वा इति सूत्रार्थे वा अस्ति महोदय। कुत्र कुत्र सूत्रार्थे वा इत्यस्ति पश्य तदेकवारं पठ। हकारस्य पदान्ते झलिपरे वा ढकारादेशः भवति इत्युक्तं अवगतं तत्। वा झलिपरे वा ढकारादेशः नास्ति पदान्ते झलि वा पदान्ते परे अथवा पदान्ते सति अथवा झल्वर्णे परे वा अवगतं महोदय। इदानीं हकारस्य पदान्ते झलिपरे महोदय हकारान्तस्य पदान्ते वा झलिपरे वा ढकारादेशः भवति इति। एवम् एवम् इदानीम् अत्र पदान्तत्वम् अस्ति सुलोपः कृतः अतः इदानीं नाम लिह् इत्येव पदम्। महोदय। अतः पदस्य अन्ते हकारः वर्तते अतः अस्य हकारस्य स्थाने ढकारादेशो भवति। ढकारादेशे सति किं भवति लिढ् इति भवति। तदनन्तरं किं भवति तदनन्तरम् उक्तानि सूत्राणि इतः पूर्वमेव आगतानि बहु पूर्वम् इदानीं न नाम सन्धिप्रकरणे आगतानि सूत्राणि। झलाञ्जशोन्ते झलाञ्जशोन्ते पदान्ते झलां चरः स्युः जशः स्युः महोदय। अतः ढकारस्य स्थाने टकारादेशः लिट् इति रूपम्। डकारः चष्य नाम तृतीयवर्णाः महोदय। आम् लिड् इति भवति तस्य पुनः वावसाने महोदय अवसाने झलां चरो वा चत्वं विकल्पेन भवति तर्हि यदा डकारस्य स्थाने टकारादेशे सति लिट् इति रूपं तदभावपक्षे लिट् इति रूपम्। महोदय इदानीं एकवारं पुनः वदामि। महोदय लिह् इत्यस्य सुप्रत्यये लिह्स् इति जाते सुलोपे इति वद सुलोपे हल्ङ्याभ्यो दीर्घात् महोदय हल्ङ्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल् इति सूत्रेण सुलोपे कृते होढः इति सूत्रेण हकारस्य स्थाने ढकारादेशे लिढ् इति जाते एकक्षणं महोदय। झलाञ्जशोन्ते महोदय झलाञ्जशोन्ते इति सूत्रेण ढकारस्य स्थाने डकारादेशे लिड् इति जाते वावसाने इति सूत्रेण वैकल्पिकत्वेन डकारस्य स्थाने चर्त्वे टकारादेशे कृते लिट् इति रूपं सिद्ध्यति। वावसाने इति सूत्रस्य वैकल्पिकत्वेन तदभावपक्षे लिड् इति रूपमपि सिद्ध्यति। अनन्तरं द्विवचने लिह् औ संहितोच्चारणे लिह्वौ समीचीनं तद् नास्ति। अत्र अन्यस्य कस्यापि सूत्रस्य प्रवृत्तिः न सम्भवति प्रवृत्तेः सम्भवः नास्ति इति कृत्वा केवलं प्रकृतिप्रत्ययमेलने लिहौ इत्येव लिहौ प्रथमा बहुवचने लिह् अस् लिहस् सकारस्य ऋत्वविसर्गयोः कृतयोः लिहः इति रूपं सिद्ध्यति। सम्बोधन प्रथमे एकवचने लिह् सु हे लिह् सु अत्र पुनः सुलोपः तद् न हल्ङ्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल् इति सूत्रेण सुलोपः। तदनन्तरं क्षम्यतां होढः इति सूत्रेण हकारस्य स्थाने ढकारादेशः झलाञ्जशोन्ते इति सूत्रेण ढकारस्य स्थाने डकारादेशः वावसाने इति सूत्रेण
ढकारस्य स्थाने वैकल्पिकत्वेन टकारादेशः हे लिट् इति रूपं सिद्ध्यति। वावसाने इति सूत्रस्य वैकल्पिकत्वेन तदभावपक्षे लिड् इत्यपि रूपं सिद्ध्यति। हे लिड्। हे लिह् औ इति स्थिते संहितोच्चारणे हे लिहौ इति रूपं सिद्ध्यति। हे लिहि अस् इति स्थिते हे लिहस् इति जाते सकारस्य ऋत्वविसर्गयोः कृतयोः हे लिहः इति रूपं सिद्ध्यति। लिह् अम् इति महोदय लिह् अम् इति स्थिते संहितोच्चारणे लिहम् इति रूपं सिद्ध्यति। औट् लिह् औ इति स्थिते संहितोच्चारणे लिहौ इति रूपं सिद्ध्यति द्वितीयाद्विवचने। द्वितीयबहुवचने पुनः लिह् शस् लिह् अस् लिहः इति रूपं सिद्ध्यति। तृतीय एकवचने लिह् आ इति स्थिते संहितोच्चारणे लिहा इति रूपं सिद्ध्यति। तृतीयाद्विवचने लिह् भ्यां संहितोच्चारणे तद् नास्ति। महोदय लिड् महोदय लिह् भ्याम् इति स्थिते होढः इति सूत्रेण हकारस्य स्थाने होढः इति किमर्थं भवति? पदान्तत्वम् अस्ति, झल्पर्कत्वमपि अस्ति, उभयमपि अस्ति। महोदय अतः हकारस्य स्थाने ढकारादेशः भ्याम् इति जाते लिड् भ्याम् लिड् भ्याम् इति जाते झलाञ्जशोन्ते इति सूत्रेण ढकारस्य स्थाने डकारादेशे कृते संहितोच्चारणे लिड् भ्याम् इति रूपं सिद्ध्यति। एवं लिड्भ्यः महोदय लिड्भिः महोदय लिड्भिः तदपि एवं रूपमेव खलु महोदय? एवमेव ए प्रत्यये लिह् ए इति स्थिते संहितोच्चारणे लिहे इति रूपं सिद्ध्यति। अनन्तरं भ्यां भ्यस् ङसि पुनः लिह् अस् अस् लिहः इति रूपं सिद्ध्यति। पुनः संहितोच्चारणे सकारस्य ऋत्वविसर्गयोः कृतयोः लिहः इति रूपं सिद्ध्यति। ङसिभ्यां भ्यस् ङस् इत्युक्ते पुनः लिहः इत्येव रूपम् अस् इति। ओस् ओ लिह् ओ इति स्थिते संहितोच्चारणे लिहो इति रूपं सिद्ध्यति। महोदय लिहोस् लिहोस् सकारस्य ऋत्वविसर्गयोः कृतयोः लिहोः इति रूपं सिद्ध्यति। आम् लिह् आम् लिहाम् अत्र नुडागमः न भवति वा? नुडागमः न भवति खलु महोदय? किमर्थं? कारणं किम्? नुडागमः रामाणां हरीणाम् इत्यादिषु सर्वत्रापि आगतं खलु, अत्र आगतः खलु, अत्र किमर्थं नागच्छति? तत्र नुडागमः अट्कु तद् न केन सूत्रेण आगतं? ह्रस्वनद्यापो नुट् इति सूत्रेण आगतम्। महोदय ह्रस्वनद्यापो नुट् अत्र ह्रस्वः नास्ति, ह्रस्व नदी नास्ति, आपः इत्यपि नास्ति, अतः अत्र
महोदय एवम् आपपि नास्ति। आपपि नास्ति, अतः अत्र केवलं वस्तुतः व्यञ्जनः अस्ति इति कारणेन वस्तुतः कथं वक्तव्यं, ह्रस्वान्तमङ्गं नास्ति, नद्यन्तमङ्गं नास्ति, आबन्तमपि अङ्गं नास्ति। आं महोदय, आं महोदय, हम्म। अतः नुडागमः न कृतः। न भवति, नुडागमः न भवति। लिह् आं संहितोच्चारणे लिहामिति रूपं सिद्ध्यति। आं महोदय, सप्तम्यकवचनं तत् लिह् इ इति स्थिते संहितोच्चारणे लिहि इति रूपं सिद्ध्यति। द्विवचनं ओः ओस् ओत् लिह् ओस् संहितोच्चारणे लिहोस् सकारस्य ऋत्वविसर्गयोः कृतयोः लिहोः इति रूपं सिद्ध्यति। सुप् लिह् सु लिह् सु इति स्थिते होढः इति सूत्रेण सकारस्य ढकारादेशे लिढ् सु इति जाते झलाञ्जषोन्ते इति सूत्रेण डकारस्य स्थाने टकारादेशे क्षम्यतां ढकारस्य स्थाने डकारादेशे लिड् सु इति जाते। अत्र वावसाने इति सूत्रेण वैकल्पिकत्वेन टकारस्य स्थाने टकारादेशे प्राप्ते तथा नास्ति अत्र अवसानमेव नास्ति खलु। वा अवसाने, अवसानं नाम किम्? आं महोदय, अवसानं वर्णाभावः अवसानम् इति। अत्र वर्णाः सन्ति खलु। सन्ति महोदय, सु इति अस्ति। आम्, अतः लिड् सु इत्यावस्थायां डहसि धुट् स्मर्यते वा? आं महोदय, ढहसि धुट् इति सूत्रेण डः अल्पप्राणमेव, डहसि धुट्। आं महोदय, डहसि धुट् इति सूत्रेण वैकल्पिकत्वेन धुडागमे। आं महोदय, वैकल्पिकत्वेन धुडागमे। धुडागमे किं भवति? लिड् धु सु इति जाते। इदानीं इति जाते खरिच इति सूत्रेण खरिझलां चरः स्युः इत्युक्ते चर्त्वे कस्य कस्य डकारस्य वा महोदय? लिड् धु सु इति वर्तते। आं महोदय, लिड् धु सु इति वर्तते। अतः सुप्रत्यये विद्यमानं सकारम् आधारीकृत्य धकारस्य स्थाने चकारः नाम चकारः नास्ति, धकारस्य स्थाने तकारः चर्त्वेन। एवमेव तदा किं भवति? लिड् सु इति भवति। इदानीं पुनः खरिचा इति सूत्रेण डकारस्य स्थाने टकारः, तेन लिट् सु लिट् सु इति रूपं सिद्ध्यति। आं महोदय, लिट् सु इति रूपं सिद्ध्यति। डसि दुट् इत्यस्य दुडागम इत्यनेन विहितस्य दुडागमस्य वैकल्पिकत्वेन तदभावपक्षे खरिच इति सूत्रेण डकारस्य टकारे लिट् सु इत्यपि रूपं सिद्ध्यति। पुनः इदं रूपं वद। आं महोदय, वदामि। लिह् सु इति स्थिते डः होठः इति सूत्रेण अकारस्य स्थाने ढकारादेशे कृते लिड् सु इति जाते। इदानीं डहसि धुट् इति सूत्रेण तद् नास्ति एकक्षणं महोदय, एकक्षणं महोदय, अहमेव वदामि। एकक्षणं महोदय, इदानीमेव उक्तं तत् सूत्रम्। ढकारस्य ढकारः झलाञ्जिषोन्ते। आं महोदय, झलाञ्जिषोन्ते इति सूत्रेण ढकारस्य स्थाने ढकारादेशे लिड् सु इति जाते। आं महोदय, लिड् सु इत्येव महोदय, लिड् सु इति जाते।
डहसि धुट् इति सूत्रेण धुडागमे वैकल्पिकत्वेन धुडागमे कृते लिड् ध सु इति जाते खरिच इति सूत्रेण धकारस्य स्थाने तकारादेशे कृते लिड् क्षम्यतां लिड् त् सु इति जाते संहितो न खरिच इति पुनः खरिच इति सूत्रेण डकारस्य स्थाने टकारादेशे कृते लिट्सु लिट् इति रूपं सिद्ध्यति अत्र डहसि धुट् इति सूत्रस्य धुडागमस्य वैकल्पिकत्वेन तदभावपक्षे इति सूत्रस्य धुडागमस्य इति न वक्तव्यम् डहसि धुट् इति सूत्रस्य वैकल्पिकत्वेन तत् पर्याप्तम् अथवा डहसि धुट् इति सूत्रेण विहितस्य धुडागमस्य वैकल्पिकत्वेन आम् महोदय डहसि धुट् इति सूत्रेण विहितस्य वैकल्पिक इति सूत्रेण विहितस्य धुडागमस्य वैकल्पिकत्वेन तदभावपक्षे लिड् सु इति स्थिते खरिच इति सूत्रेण डकारस्य स्थाने टकारादेशे लिट्सु इत्यपि रूपं सिद्ध्यति एवम् अस्तु अनन्तरं हकारान्त विशेषप्रातिपदिकानि वयम् अग्रिमकक्षायां पश्यामः एतावत्पर्यन्तं हकार सामान्यप्रातिपदिकं हकारान्त सामान्यप्रातिपदिकं दृष्टं विशेषप्रातिपदिकेषु प्रक्रिया कथं भवति इति अग्रे पश्यामः आम् महोदय अस्ति धन्यवादः महोदय नमस्कारः नमस्कारः